ॐ श्री गणेशाय नमः। अथ श्री महामृत्युञ्जय स्तोत्रम् विनियोगः। ॐ अस्य श्री महामृत्युञ्जय स्तोत्रमन्त्रस्य श्री मार्कण्डेय ऋषिः अनुष्टुप् छन्दः। श्री मृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्यु शान्त्यर्थं सकलेश्वर प्राप्त्यर्थं जपे विनियोगः। अथ ध्यानम्। चन्द्रार्काग्नि विलोचनं स्मितमुखं पद्मद्वयान्त स्थितं मुद्रापाशमृगाक्षसत्रविलस्तपाणिं हिमांशुप्रभं कोटिन्दुप्रगलत्सुधाप्लुततमुं हारिदिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठं उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोदधूलितसर्वाङ्ग नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तं व्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति।
शिवसेनां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डे कृतं स्तोत्रं यः पठेच्च वत्सन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगे पीडितं कर्मबन्धनैः। तावत्सवद्गतः प्राणस्त्वविचितोऽहं सदा मृड इति विज्ञापये देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीपितृस्तोत्रम् अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीच्योस्तथा सप्तऋषीणां तथा निशां तान् नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्भसस्तथा द्यावा पृथ्वी वो व्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां च नेतॄंश्च च सर्वलोक नमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यः तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पित्रं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निशोममयं विश्वं यत् एतद् शेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणी श्रैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यो
यः पितृभ्यो यथा मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। श्री शनि शनिभार्या स्तोत्रम्। यः पुरा राज्यभ्रष्टाय ललाय प्रददो किल स्वप्ने सौरिः स्वं मन्त्रम् सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो अर्कपुत्राय शनैश्चराय निहारवर्णानजननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वये फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गे कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णरौद्रान्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुक्तः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कल्लही कंटकी च अपि अजामही शीतुरङ्गमा। नामानि शनिभार्यः नित्यं जपति यः पुमान् तस्य दुःखाः विनश्यन्ति सुखसौभाग्यं वर्धते। इति श्री शनि शनिभार्या स्तोत्रं सम्पूर्णम्। अथ श्री हनुमदष्टकम्। वीरत्वमादिथरविं तं सा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हतुर्मीशः। देवैः स्तुतस्तवमुच्चय निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रातुर्भयादवसदत्र वीरकपीशः शापान्मुनेरघुवरं प्रतिवीक्षमाणः। आनीय त्वं करोः प्रभुमार्तिहीनम् जानाति को न भुवि सङ्कटमोचनं त्वाम्। विज्ञापयन जनकजा स्थितिमीशवर्यम् सीता विमार्गण परस्य कपिर्गणस्य प्राणानररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम्। शोकान्वितां जनकजां कृतवान् शोकाम् मुद्रां समर्पये रघुनन्दन नामयुक्ताम्।
हत्वा रिपुनरिपुरं हुतवान् कृशानो जानाति को न भुवि सङ्कटमोचनं त्वाम् श्रीलक्ष्मणा निहतवान् युधि मेघनादो द्रोणाचलं त्वमदुपाटय औषधार्थम् आनीय त्वं विहितवान् सुमन्थमाशु जानाति को न भुवि सङ्कटमोचनं त्वाम् युद्धे दशासे विहिते किल्लनागपाशैर्बद्धां विलोकय वृतनां मुमुहे खरारिः आनीये नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातु मनसं त्वहि रावणं त्वाम् सैन्यान्वितं निहतवान् नीलात्मजं द्राक जानाति को न भुवि सङ्कटमोचनं त्वम् वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिहि यत् वैकनाहार्यम् एतद्विचारे हरसङ्कटमाशु मे त्वम् जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्तलाङ्गुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतीतराम् हनुमत अष्टकम् एतदनुत्तमं सुकवि भक्तसुधी तुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम्।